तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अपत्यं पौत्रप्रभृतिगोत्रम् इति गोत्रसंज्ञा सम्पन्ना। इदानीं युवसंज्ञा उच्यते। जीवति तु वंश्ये युवा इति सूत्रेण। जीवति तु वंश्ये युवा। जीवति इति सप्तम्यन्तं पदम्। जीवत्, जीवति, जीवन्ति, जगज्जगति जगन्ति इतिवत् जीवति जगति इति सप्तम्याम् एकवचने। तु इति अव्ययम्। वंश्ये, वंशे भवः, वंश्यः। पुल्लिङ्गेपि वक्तुं शक्यते। जीवति वंश्यः, जनः इति। अतः जीवन् जीवन्तौ जीवन्तः इति पुल्लिङ्गेपि वक्तुं शक्यते। वंशे भवः वंश्यः। दिगादिभ्यो यत् इति तत्र भवार्थे यत् प्रत्यये वंश्यः इति अर्थः। युवा, युवन् इति शब्दः युवा युवानौ युवानः इति प्रथमैकवचने अस्ति। अत्र अपत्यं पौत्रप्रभृति गोत्रम् इति सूत्रात् अपत्यं पौत्रप्रभृति इति सूत्रम् इति पदद्वयम् अत्र अनुवर्तते। एवञ्च सूत्रार्थः भवति वंश्ये पित्रादौ जीवति सति। वंश्ये जीवति। वंशे भवाः, वंशे विद्यमानाः ये सन्ति पूर्वजाः, तेषु जीवत्सु सत्सु पौत्रादेः यदपत्यम्, पौत्रादेः नाम तृतीयापत्यस्य यदपत्यं नाम चतुर्थादि, चतुर्थादि अपत्यं यद्वर्तते तस्य युवसंज्ञमेव, न तु गोत्रसंज्ञम् इति। एतत् नियमसूत्रं भवति। नाम अपत्यं पौत्रप्रभृति गोत्रम् इति सूत्रेण पौत्रप्रभृति गोत्रसंज्ञा उक्ता। नाम तृतीयस्य वा चतुर्थस्य वा पञ्चमस्य वा गोत्रसंज्ञा उक्ता। परन्तु यदि वंश्ये कश्चित् जीवति, पित्रादिः जीवति, तर्हि चतुर्थापत्यं यद्वर्तते तस्य युवसंज्ञमेव भवति, न तु गोत्रसंज्ञम् इति। तत्र किं कार्यम् इति चेत् प्रक्रिया भेदः भवति, रूपभेदः भवति। तत् कार्यं भवति। इदानीं जीवति, वंशे वंशः उत्पादकपित्रादिपरम्परा। वंशो नाम कः इत्युक्ते उत्पादकपित्रादिपरम्परा एव वंशः। तत्र भवः वंश्यः। दिगादित्वाद् यत्, दिगादिभ्यो यत् इति सूत्रेण यत् प्रत्ययः वंश्यः इति तद्धितान्तं पदम्। तदाह वंशे पित्रादौ जीवति इति। वंश्ये जीवति इत्युक्ते वंशे पित्रादौ जीवति इत्यर्थः। जीवति इति सप्तम्यन्तं, जीवति इति सप्तम्यन्तं पौत्रादेः यदपत्यम्
पूर्वसूत्रात् पौत्रप्रभृति इत्यनुवृत्तं षष्ठ्या विपरिणम्यते इति भावः। पूर्वसूत्रात् पौत्रप्रभृति इत्यनुवृत्तं षष्ठ्या विपरिणम्यते। अपत्यं पौत्रप्रभृति इति सूत्रात् पौत्रप्रभृति इति यदनुवृत्तं तत् षष्ठ्या विपरिणम्यते, अतः पौत्रादेः इति उक्तं। पौत्रादेः यदपत्यम् इति। यदपत्यमिति तस्यापत्यमिति सूत्रात् तदनुवृत्तेः अपत्यमिति अनुवृत्तेः, अतः यदपत्यं पौत्रादेः यदपत्यं तत् युवसंज्ञं भवति इति। तुः अवधारणे युवा इत्यनन्तरं द्रष्टव्यः। जीवति तु इति तु शब्दः अस्ति, तस्य अन्वयः कुत्र वक्तव्यः, तस्य अर्थः कः इति चेत् तु इति अवधारणार्थे वर्तते, एव इत्यर्थे वर्तते। तस्य कुत्र अन्वयः वक्तव्यः इति चेत् युवा इत्यनन्तरं वक्तव्यः। नाम जीवति वंश्ये युवा एव, अत एव युवसंज्ञमेव इति अर्थे लिखितम्। वंश्ये जीवति, वंश्ये पित्रादौ जीवति सति युवसंज्ञमेव भवति। किं? पौत्रप्रभृति अपत्यं, नाम पौत्रादेः यदपत्यं चतुर्थादि तद् युवसंज्ञमेव भवति इति। तुशब्दस्य युवा इत्यनन्तरमन्वये युवातु इति, नाम युवा एव युवसंज्ञमेव इति तात्पर्यम्। युवसंज्ञमेव भवति इति। अतः तुः अवधारणे युवा इत्यनन्तरं द्रष्टव्यः, तदाह युवसंज्ञमेवेति, युवसंज्ञमेव भवति इति। तेन एकसंज्ञाधिकारबहिर्भावेऽपि गोत्रसंज्ञायाः अपि अस्मिन् न समावेशः इति भावः। वस्तुतः आकडाराद् एका संज्ञा इति वर्तते। कडाराः कर्मधारये इत्यतः प्राक् तत्र याः संज्ञाः उक्ताः तत्र एकस्य एका एव संज्ञा या परा अनवकाशा च इति उक्तम्। अत्र तु गोत्रसंज्ञा वा युवसंज्ञा वा एकसंज्ञाधिकारे नास्ति। आकडारादेका संज्ञा इति एकसंज्ञाधिकारे न वर्तते। तर्हि अत्र द्वयोः संज्ञयोः, नाम गोत्रसंज्ञायाः युवसंज्ञायाश्च समावेशः भवितुं शक्यते खलु। युवसंज्ञमेव इति कथमुच्यते? गोत्रसंज्ञापि भवितुमर्हति। यतोहि आकडारादेका संज्ञा इति अधिकारे एतत् सूत्रद्वयं नास्ति। आकडाराधिकारे वर्तते चेत्, एकाधिकारे वर्तते चेत् तदा तु एका एव संज्ञा इति वक्तुं शक्यते। अत्र गोत्रसंज्ञा युवसंज्ञा च एकसंज्ञाधिकार बहिर्भूता संज्ञा, अतः अत्र द्वयोः संज्ञयोः समावेशः भवितुं शक्यते खलु इति प्रश्नः। अतः तेन नाम युवसंज्ञमेव इति कथनेन एकसंज्ञाधिकारबहिर्भावेऽपि, नाम गोत्रसंज्ञायाः युवसंज्ञायाश्च एकसंज्ञाधिकारबहिर्भावेऽपि गोत्रसंज्ञायाः अपि अस्मिन् न समावेशः। युवसंज्ञाविषये गोत्रसंज्ञापि प्रवर्तते इति वक्तुं न शक्यते। युवसंज्ञया सह गोत्रसंज्ञायाः समावेशे तु शालङ्काः इति पैलीयाः इति च न स्यात्। द्वयोः संज्ञयोः समावेशे कः क्लेशः, का आपत्तिः, कुत्र दोषः भवति इति चेत् युवसंज्ञया सह गोत्रसंज्ञायाः समावेशे तु शालङ्काः इति पैलीयाः इति च न स्यात्। शालङ्काः पैलीयाः इति रूपद्वयं न भवेत्। शलङ्कुः कश्चित्, तस्य गोत्रापत्यं शालङ्किः इञ्,
पैलादिगणे शालङ्कीति पाठात् प्रकृतेः शलङ्कादेशश्च। शलङ्कुः कश्चित्। इदानीं द्वयोः समुज्जयोः समावेशे शालङ्काः इति न भवति, पैलीयाः इति रूपं न भवति इति उक्तवान्। कथं न भवति इति चेत् शलङ्कुः नाम कश्चित् महर्षिः, तस्य गोत्रापत्यं शालङ्किः इति भवति। नाम शलङ्कु इति वर्तते उकारान्तशब्दः, अतः अत इन् इति तु न भवति। तर्हि कः कथम् इन् प्रत्ययः इति चेत् पैलादिभ्यश्च इति पैलादिगणे एव शालङ्की इति शब्दपाठः कृतः। तेनैव शालङ्कीति पाठादेव तत्र शलङ्कु इत्यस्य शलङ्कादेशः पुनः इन् प्रत्ययश्च ज्ञाप्यते। पैलादिभ्यश्च इति गणपाठे शालङ्की इति शब्दपाठः कृतः, तेनैव इन् प्रत्ययः अपि शलङ्कादेशः अपि ज्ञायते, तेन शालङ्की इति सिद्ध्यति। अतः इदानीं शालङ्केः अपत्यं शालङ्किः कः इत्युक्ते शलङ्कोः गोत्रापत्यं, शलङ्कोः गोत्रापत्यं शालङ्किः। शालङ्केः अपत्यं नाम चतुर्थापत्यं। तस्य इदानीं युवसंज्ञा अस्ति, सः कः भवति इति चेत् तत्र शालङ्की इत्यस्मात् युवापत्यमित्यर्थे यनिनोश्च इति फक् प्राप्तः, फक् भवति। फक् भवति चेत् पैलादिभ्यश्च इति सूत्रेण शालङ्की इति शब्दः पैलादिगणे अस्ति, अतः पैलादिभ्यश्च इति सूत्रेण युवप्रत्ययस्य तत्र लुक् भवति। पैलादिभ्यश्च इति पूर्वमुक्तम्। तत्र एभ्यः युवप्रत्ययस्य लुक् इति उक्तम्। एभ्यः पैलादिभ्यः युवप्रत्ययस्य लुक्। युवप्रत्ययस्य लुक् भवति चेत् फक् प्रत्ययस्य शालङ्की इत्यस्मात् यः फक् प्रत्ययः उक्तः यज्ञोश्च इति सूत्रेण तस्य फक् प्रत्ययस्य युवप्रत्ययस्य लुक् भवति। लुक् भवति चेत् पैलादिभ्यश्च इति तस्य लुक्, तस्य नाम फक् प्रत्ययस्य युवप्रत्ययस्य लुक् भवति। तर्हि इदानीं शालङ्किः इत्येव अस्ति। नाम शालङ्केः युवापत्यमित्यर्थे शालङ्किः इत्येव जातम्, यतोहि युवप्रत्ययस्य फक् प्रत्ययस्य लुक् जातः। शालङ्केः नाम युवापत्यस्य शालङ्केः छात्राः इत्यर्थे इनश्च इति सूत्रेण अणि अणि कृते इन् प्रत्ययान्तात् इदानीम् अण् छात्राः इत्यर्थे अण् प्रत्यये शालङ्काः इति रूपं भवति। शालङ्की अण् इकारस्य यस्य चेति लोपे शालङ्कु अशालङ्क बहुवचने शालङ्काः इति रूपं भवति। एवमेव तथा च इदानीम् इन् प्रत्ययान्तविषये उक्तम् अग्रे, नाम फक् प्रत्ययान्तविषये उक्तम्, इदानीं फिन् प्रत्ययान्तविषये उच्यते। पीलायावा इति पीलायाः गोत्रापत्यं पैलः। पीलायाः गोत्रापत्यं पैलः इति पीलायाः गोत्रापत्यमित्यर्थे पीलायावा इति सूत्रेण अण्, तर्हि पैलः इति निष्पन्नम्। पैलस्य युवापत्यं, पैलस्य अपत्यम् इत्युक्ते पीलायाः युवापत्यं चतुर्थादि। सः अपि पैल एव भवति। कथम् इति चेत् पैल इत्यस्मात् अणोद्व्यचः इति सूत्रेण फिञ् प्रत्ययः प्राप्तः। पैल फिञ्। इदानीं पैलादिभ्यश्च इति सूत्रेण युवप्रत्ययस्य फिञ् प्रत्ययस्य लुक् भवति, तर्हि पैलः इत्येव सिद्धम्। नाम पीलायाः युवापत्यं पैलः इति सिद्धम्। इदानीं पैलस्य छात्राः, पैलस्य यूनः छात्राः इत्यर्थे तत्र वृद्धाच्छः इति इदानीं छप्रत्ययो भवति, तर्हि पैलीयाः इति रूपम्। नाम पैलस्य छात्राः पैलीयाः, तत्र शालङ्केः छात्राः
शालङ्काः यतोहि तत्र इनश्च इति अण् अत्र वृद्धाच्छः इति छ प्रत्ययः अतः शालङ्काः पैलीयाः एवं रूपेण तत्र फक् प्रत्यये एकं रूपं फिन् प्रत्यये अपरं रूपम् अत्र इदानीं द्वयोः संज्ञयोः समावेशे नाम गोत्रसंज्ञायाः युवसंज्ञायाश्च समावेशे नाम एकसंज्ञाधिकार बहिर्भूतसंज्ञयोः गोत्रयोः समावेशे तु गोत्रे लुगचि इति फक्पिनोः अलुक् प्रसज्येत नाम अजादौ प्राग्दीव्यतीये विवक्षिते नाम छप्रत्यये ईयादेशे अजादौ प्राग्दीव्यतीये विवक्षिते गोत्रप्रत्ययस्य अलुक् इति उक्तम् गोत्रप्रत्ययस्य लुक् न भवति गोत्रप्रत्ययस्य तत्र लुक् न भवति चेत् गोत्रप्रत्ययस्य अलुक् इति गोत्रप्रत्ययस्य अलुक् भवति चेत् इदानीं तत्र शालङ्काः इति रूपं न सिद्ध्यति गोत्रे लुगचि इति गोत्रप्रत्ययस्य अलुक् स्यात् इति उक्तम् गोत्रयुवसंज्ञयोः समावेशे तु गोत्रे लुगचि इति फक्पिनोः अलुक् प्रसज्येत इत्यलम् फक्पिनोः अलुक् स्यात् यतोहि द्वयोः संज्ञयोः समावेशः अस्ति अतः इदानीं गोत्रम् इत्युक्तेपि युवसंज्ञा इत्युक्तेपि समाना एव भेदः नास्ति तर्हि गोत्रे लुगचि इति सूत्रेण अत्र लुक् स्यात् यद्यपि अत्र लुक् भवेत् पैलादिभ्यश्च इति सूत्रेण लुक् उक्तः परन्तु इदानीं गोत्रे लुगचि इति सूत्रेण गोत्रसंज्ञा अपि अस्ति इति कारणेन यतोहि गोत्रयुवसंज्ञयोः भेदः नास्ति अतः समावेशे द्वयोः संज्ञयोः समावेशे गोत्रे लुगचि इति सूत्रेण पप्पिनोः अलुक् स्यात् अलुक् भवति चेत् पुनः इदानीं शालङ्कायन इति स्यात् शालङ्कायन इत्यस्मात् पुनः छात्राः इत्यर्थे पुनः च प्रत्यये शालङ्कायनीय इति किमपि अनिष्टं स्यात् एवमेव तत्र पैलाः पैलः इत्यत्रापि फिञ् प्रत्ययस्य अलुकि पैलायनि तस्मात् पुनः इनश्च इति अणि अथवा पुनः वृद्धाच्छः इति छ प्रत्यये वा पैलायनीय इति किमपि अनिष्टं स्यात् अतः गोत्रसंज्ञायाः युवसंज्ञायाश्च अत्र समावेशः नास्ति द्वयोः संज्ञयोः समावेशे शालङ्काः इति रूपं न स्यात् एवमेव पैलः पैलः इति रूपमपि न स्यात् यतोहि द्वयोः संज्ञयोः समावेशे तत्र भक्तिनोः गोत्रे लुगचि इति सूत्रेण अलुक् स्यात् यतो वस्तुतः यञ्जनोश्च इति यः फक् आसीत् तस्य पैलादिभ्यश्च इति लुक् कृतः एवमेव तत्र अणोद्यचः इति सूत्रेण यः पिन् कृतः पैलशब्दात् तस्यापि तत्र लुक् कृतः पैलादिभ्यश्च इति सूत्रेण अतः पैलीयाः शालङ्काः इति रूपं सिद्ध्यति अन्यथा अनिष्टं स्यात् हप्पिनोः अलुकि गोत्रे लुगचि इति सूत्रेण अवगतम् बालमनोरमा अवगता वा आम्, हम्म महोदय हम्म तत्र पैलस्य यूनः छात्रा इत्यस्य अर्थः कः? पैलस्य यूनः यूनः इत्युक्ते इदानीं पैलः कः भवति पैलः गोत्रापत्यमपि भवति पैलः हाँ, युवापत्यमपि भवति पत्रमपि, हाँ। तर्हि स्पष्टतार्थं सः उक्तवान् पैलस्य यूनः नाम युवापत्यस्य इत्यर्थः हम्म, नो चेत् गोत्रापत्यस्य इत्यर्थे अर्थः भवेत् हम्म, यतोहि पैलः नाम पीलायाः गोत्रापत्यं पैलः पीलायाः युवापत्यमपि पैलः एव हम्म, यदि ठीक। पैलस्य इति केवलं वदामः तर्हि हम्म, पैलस्य नाम
पीलायाः गोत्रापत्यस्य इत्यर्थः वा अथवा हम्म। पीलायाः युवापत्यस्य इत्यर्थः युवापत्यस्य। वा इति सन्देहः स्यात्। अस्तु। तदर्थं स्पष्टतार्थं सः लिखितवान् पैलस्य हम्म। युवापत्यस्य छात्राः छात्रा। इति। हम्म। हम्म। सम्यक्। एवमेव पूर्वमपि शालङ्केः यूनः छात्राः। नाम शालङ्किः कः? शलङ्केः गोत्रापत्यं शलङ्कोः गोत्रापत्यमपि शालङ्किः, हम्म। शलङ्कोः युवापत्यमपि युवापत्यस्य। शालङ्किः। हम्म। शालङ्केः अपत्यम् इति वदामः, शालङ्केः छात्राः इति वदामः, तर्हि गोत्रापत्यस्य वा युवापत्यस्य वा इति सन्देहः स्यात्। अतः यूनः इति स्पष्टतया लिखितवान्। अस्तु। सम्यक्। हम्म। धन्यवादः। हम्म। अनन्तरम् अन्येषां सन्देहः अवगतम्। अस्ति? ओके। इदानीं तत्त्वबोधिन्यां तत्रापि बहु व्यत्यासः नास्ति आदौ। अनन्तरं तत्र विचाराः सन्ति। आदौ तावत् जीवति तु वंश्ये पितामहाद्युत्पादकप्रबन्धः वंशः तत्र भवः वंश्यः दिगादित्वाद्यत्। वंशः इत्युक्ते इदानीं तत्र पित्रादिवंशः उच्यते। अस्मिन् वंशे उत्पन्नः एवं रूपेण गर्गवंशे उत्पन्नः, भरद्वाजवंशे उत्पन्नः एवं रूपेण उच्यते। तत्र पितृपितामहादि उत्पादकप्रबन्धः उत्पादकव्यवस्था परम्परा या वर्तते, तदेव कुलं भवति, स एव वंशः भवति। तस्मिन् वंशे भवः वंश्यः दिगादित्वाद् यत् पौत्रप्रभृति इत्यनुवृत्तं षष्ठ्या विवरणं यते व्याख्यानात् गोत्राद्योन्यस्त्रियाम् इति लिङ्गाच्च गोत्राद्योन्यस्त्रियाम् इति तत्र गोत्रप्रत्ययात् युवापत्ये गोत्राद्योनि अस्त्रियाम् इति उक्तम्। अतः तत्र गोत्रात् युवापत्ये इति कथितमिति कारणेन पौत्रप्रभृति पौत्रादेः यदपत्यम् इति ज्ञायते। नाम गोत्रप्रत्ययः गोत्रम् इति पृथक्, युवापत्यम् इति पृथक्। अतः तत्र पौत्रादेः यदपत्यम् इति ज्ञायते। अतः पौत्रप्रभृति तावदेव नास्ति, तत्र पौत्रादेः इति षष्ठ्यन्तं स्वीकरणीयम्। इत्यतः पौत्रादेः इति पौत्रादेः इति षष्ठ्यन्तं कथम् इत्युक्ते एवम्। तु शब्दः भिन्नक्रमः युवा इत्यस्मात् परो बोध्यः। तु शब्दः कुत्र योजनीयः? जीवति तु इत्यत्र योजनीयो वा, वंश्ये तु इत्यत्र योजनीयो वा, युवा तु इत्यत्र योजनीयो वा, कुत्र योजनीयः इत्युक्ते तु शब्दः भिन्नक्रमः तु शब्दः भिन्नक्रमः युवा इत्यस्मात् परो बोध्यः। नाम यत्र उक्तः तत्र नास्ति, अपि तु युवा इत्यस्मात् वक्तव्यः इति भिन्नक्रमः। नाम वंशे जीवति इति पदद्वयं परित्यज्य अन्यत्र युवा इत्यत्र तत्र वक्तव्यः। तस्मात् परो बोध्यः स च एवकारार्थः इति व्याचष्टे। स च एवकारः नाम तुशब्दः एव इति अवधारणार्थं कथयति इति। तद्व्याचष्टे युवसंज्ञमेवेति युवसंज्ञमेव स्यात् इति तुशब्दस्य अर्थः उक्तः। तेन एकसंज्ञाधिकारबहिर्भूतयोरपि गोत्रयुवसंज्ञयोः न समावेशः इति भावः। एतद् बालमनोरमायामपि एवमेव अस्ति, भवन्ति अवगतम् इति चिन्तयामि। नन्वस्तु संज्ञाद्वयस्य समावेशः को दोषः इति चेत् मैवम्। ननु अस्तु संज्ञाद्वयस्य समावेशः, गोत्रसंज्ञापि भवतु युवसंज्ञापि भवतु, कः क्लेशः इति चेत् मैवम् एवं वक्तुं न शक्यते। किमर्थं? शालङ्काः पैलीयाः इत्यसिद्धिप्रसङ्गात्। शालङ्केः यूनः छात्राः, पैलस्य यूनश्छात्राः इति शालङ्काः
पैलीयाः इति रूपं साधनीयं तद् न सिद्ध्यति इत्यसिद्धिप्रसङ्गात् तथा हि शलङ्केः अपत्यं शालङ्किः शलङ्केः अपत्यं शालङ्किः पैलादिषु पाठात् इन् शलङ्कादेशौ पैलादिषु पाठात् पूर्वमे उक्तमस्ति पैलादिभ्यश्च इति सूत्रे शालङ्की इति शब्दपाठात् तत्र शलङ्को इत्यस्य स्थाने शलङ्क इत्यादेशः इन् प्रत्ययश्च तत्र ज्ञापितो वर्तते निपातितो वर्तते अतः शालङ्केः अपत्यम् इति तत्र शालङ्किः एव भवति शालङ्केः युवापत्यम् इति अर्थे यनियोश्च इति प्रत्ययः तस्य फैलादिभ्यश्च इति सूत्रेण लुक् अतः शालङ्केः युवापत्यं शालङ्किरेव भवति ततः शालङ्केः यूनश्छात्राः इत्यर्थविवक्षायाम् इनश्च इति अणि शालङ्काः इति रूपं भवति तथा पीलायाः अपत्यं गोत्रापत्यं वा पीलायाः पीलाया वा इति अणि पैलः पीलायाः गोत्रापत्यं पीलायाः युवापत्यं तस्यापत्यं युवा इति अणोद्वचः इति फिन् पीलायाः गोत्रापत्यं पैलः इति जातमेव क्लेशः नास्ति पीलाया वा इति अण् पीलायाः युवापत्यं नाम पैलस्य अपत्यमित्यर्थः नाम युवापत्यमिति तात्पर्यं तस्मिन् अर्थे अणोद्वचः इति फिन् प्राप्तः परन्तु तस्य पैलादिभ्यश्च इति लुक् ततः पैलस्य यूनश्छात्राः पैलीयाः इति भवति ततः पैलस्य यूनश्छात्राः पैलीयाः इति भवति पैलस्य यूनः छात्राः इत्यर्थे पैलीयाः इति रूपम् इष्टमस्ति अतः तत्र गोत्रयूनोः नाम गोत्रसमुज्ञायाः युवसमुज्ञायाश्च समावेशे तु गोत्रे लुगची गोत्रे अलुक् गोत्रे अलुक् अचि इति अजादौ प्राग्दिव्यतीये विवक्षिते गोत्रप्रत्ययस्य अलुक् स्यादिति अक्पिनोः अलुक् प्रसज्येत तदा शालङ्काः पैलीयाः इति रूपं न स्यात् इति एतावत्पर्यन्तं बालमनोरमायाः तत्त्वबोधिन्याश्च समानः विचारः इदानीं तत्र अग्रे विचारः क्रियते तत्त्वबोधिन्यां न च परत्वाद् यूनिलुक् भविष्यति यूनिलुक् इति सूत्रमस्ति खलु अजादौ प्राग्दिव्यतीये विवक्षिते युवप्रत्ययस्य लुक् स्यादिति तत्र युवप्रत्ययस्य लुकि इष्टसिद्धिर्भवति खलु नाम अत्रापि युवप्रत्ययस्य एव लुक् कृतः पैलादिभ्यश्च इति सूत्रेण तत्र युवप्रत्ययस्य एव लुक् कृतः तद्वत् अत्र परत्वात् परत्वात् तो हि तत्र पैलादिभ्यश्च इति 2459 सूत्रम् पुनः यूनिलुक् यूनिलुक् इति 4190 पूर्वमस्ति परत्वाद् यूनिलुक् भविष्यति नाम पैलादिभ्यश्च इति सूत्रापेक्षया परं सूत्रमस्ति यूनिलुक् इति सूत्रम् अतः परत्वात् यूनिलुक् भविष्यति यूनिलुक् इति सूत्रेण लुक् भवति चेत् पुनः इष्टसिद्धिः भवत्येव इष्टसिद्धिः भवति चेत् पुनः पैलादिभ्यश्च इति तत्र सूत्रेण किमर्थं लुग् वक्तव्यः अतः परत्वात् पैलादिभ्यश्च इत्यपेक्षया परत्वात् यूनिलुक् इति लुग् भविष्यति तर्हि तेन लुग् भवति चेदपि इष्टमेव सिद्ध्यति खलु इति न च वाच्यम् एवं न वक्तव्यं किमर्थं ततोऽपि परत्वात् नाम योनिलुक् इत्यस्मादपि परं सूत्रमस्ति फक्पिनोरन्यतरस्याम् इत्ययं हि योनिलुकः एवापवादः अयं फक्पिनोरन्यतरस्याम् इति
यः लुक् वर्तते सः वैकल्पिकः, सः यूनिलुक् इत्यस्मादपि अपवादः। तदेव मूलेपि लिखितं पक्विनोरन्यतरस्यां। तत्र यूनिलुक् इति नित्ये लुकि प्राप्ते विकल्पार्थं सूत्रम् इति तत्र उक्तम्। अतः यूनिलुक् इति सूत्रेण नित्ये लुकि प्राप्ते पक्विनोः इति विकल्पः उक्तः। अतः पक्विनोः इति यूनिलुक् इत्यस्यापि अपवादः अथवा परत्वात् परः अस्ति। अतः ततोपि नाम योनिलुक् इत्यस्मादपि परत्वात् भक्तिनोः इति विकल्पापत्तेः। भक्तिनोरन्यतरस्याम् इति सूत्रं प्रवर्तते चेत् विकल्पेन खलु लुक्, विकल्पः भवति चेत् रूपद्वयं पुनः भवति। अतः परत्वात् यूनिलुक् भविष्यति इति वक्तुं न शक्यते इति तात्पर्यम्। न च सिद्धान्तेऽपि विकल्पः शङ्क्यः। सिद्धान्ते तावत् विकल्पः एव भवतु, भक्तियोरन्यतरस्याम् इति सूत्रेण विकल्पेन भवतु, कः क्लेशः इति चेत् तत्र उच्यते सिद्धान्तेऽपि विकल्पः न शङ्क्यः। किमर्थम् इति चेत् भक्तियोरन्यतरस्याम् इत्ययं हि यूनिलुकः एव अपवादः। भक्तियोरन्यतरस्याम् इति अपवादः यः अस्ति सः केवलं यूनिलुक् इत्यस्यैव अपवादः। यूनिलुक् इति सूत्रं बाधित्वा भक्तियोः इति प्रवर्तितुं शक्यते, परन्तु न तु पैलादिभ्यश्च इत्यस्य। इदानीम् अत्र अस्माभिः पैलादिभ्यश्च इति सूत्रेण भक्तियोः लुक् उक्तः। अतः पैलादिभ्यश्च इति सूत्रमपि बाधित्वा तत्र भक्तियोः इति सूत्रं प्रवर्तितुं न शक्यते। किमर्थम् इति चेत् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति परिभाषा अस्ति। अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा। अनन्तरस्य इत्युक्ते अविद्यमानम् अन्तरं, साक्षात् यद्वर्तते, साक्षात् यत् सूत्रं वर्तते तस्यैव, नाम साक्षात् पूर्वं यत् सूत्रमस्ति तस्यैव बाधकत्वं भवति, न तु तद्व्यवधानयुक्तस्य। अत्र पैलादिभ्यश्च इति सूत्रं तत्र बहु पूर्वमस्ति। अतः तत्सूत्रं बाधितुं भक्तिनोः इत्यस्य सामर्थ्यं नास्ति। केवलं यूनिलुक् इति सूत्रमेव बाधित्वा भक्तिनोः इति प्रवर्तितुं शक्यते। अतः पैलादिभ्यश्च इत्यस्य कोऽपि क्लेशः एव नास्ति। अतः पैलादिभ्यश्च इति सूत्रं तत्र प्रवर्तितुं शक्यते। अतः भक्तिनोः इत्ययं हि यूनिलुकः एव अपवादः, न तु पैलादिभ्यश्च इत्यस्य। अतः पैलादिभ्यश्च इति सूत्रेण लुक् प्रवर्तितुं शक्यते इति तात्पर्यम्। यद्यपि यूनिलुग् अपवादः अपि भक्तिनोः इति विकल्पः परत्वात् पैलादिभ्यश्च इति लुकमपि बाधेत इति वक्तुं शक्यम्। नाम यद्यपि यूनिलुक् अपवादः अपि भक्तिनोः इति विकल्पः, यूनिलुक् इति सूत्रस्य अपवादः एव खलु भक्तिनोः इति सूत्रम्। अतः यद्यपि यूनिलुक् इति सूत्रं बाधित्वा भक्तिनोः इति अपवादः विकल्पः प्रवर्तेत, तथापि परत्वात् पैलादिभ्यश्च इति लुकमपि, नाम भक्तिनोः इति यः विकल्पः अस्ति सः परत्वात् पैलादिभ्यश्च इति लुकमपि बाधेत। नाम यतोहि पैलादिभ्यश्च इति सूत्रेण लुक् करणीयो वा भक्तिनोः इति लुक् करणीयो वा इति चेत् विप्रतिषेधे परं कार्यं। परं किं? परम् इत्युक्ते भक्तिनोः इति लुक्, स तु विकल्पः। अतः पैलादिभ्यश्च इति पूर्वसूत्रमपि, पूर्वं लुकमपि बाधित्वा विकल्पेन तत्र भक्तिनोः इति लुक् प्रवर्तेत इति वक्तुं शक्यम्। तथापि, नाम यद्यपि वक्तुं शक्यम् इत्यत्र अन्वयः, यद्यपि एवं रूपेण वक्तुं शक्यं, तथापि परादपि अन्तरङ्गस्य बलीयस्त्वात्। इदानीं विप्रतिषेधे परं कार्यमिति उक्तं, परादपि अन्तरङ्गं बलवत् खलु। पूर्वप्रनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति अस्ति।
अतः पूर्वापेक्षया परापेक्षया अन्तरङ्गं बलवत्। अत्र अन्तरङ्गं किम् इत्युक्ते पैलादिभ्यश्च इति सूत्रमेव अन्तरङ्गम्। हत्पिनोः इति बहिरङ्गं भवति। कथं बहिरङ्गम् इत्युक्ते तत्र अजादौ प्राग्दीवितीये विवक्षिते फक् पिनोः युवप्रत्ययोः लुक् स्यात् लुक् वा स्यात् इति एवं रूपेण तत्र तादृशं निमित्तीकृत्य फक् पिनोः इति सूत्रं प्रवर्तते। पैलादिभ्यश्च इति तथा नास्ति। पैलादिगणपठितेभ्यः शब्देभ्यः तत्र युवप्रत्ययस्य लुक् भवति तावदेव। अतः अत्र बहु निमित्तं नापेक्षते। अतः पैलादिभ्यश्च इति अन्तरङ्गं भवति। अतः अन्तरङ्गस्य बलीयस्त्वात् पैलादिभ्यश्च इति नित्यः एव लुग् इत्याहुः। पैलादिभ्यश्च इति नित्यः एव लुग् भवति इत्याहुः। एवं रूपेण अ, तत्त्वबोधिन्यां विचारः कृतः। इदानीं एतत् सूत्रम् अवगतम् इति चिन्तयामि। प्रश्नः अस्ति वा? तत्त्वबोधिन्यां पारमन्वयं तु जातमस्ति। अवगतम्। अन्ततो गत्वा पैलादिभ्यश्च इति अन्तरङ्गत्वात् तत्र नित्यमेव लुग् भवति इति तात्पर्यं। येन शालङ्काः पैलीयाः इति रूपं सिद्ध्यति इति तत्र तात्पर्यम्। इदानीम् अग्रिमं सूत्रमस्ति भ्रातरित्यज्यायसि। अनेन सूत्रेणापि युवसंज्ञा एव विधीयते। भ्रातरि च ज्यायसि। ज्येष्ठे भ्रातरि जीवति कनीयान् चतुर्थादिः युवसंज्ञश्च स्यात् इति। अत्र जीवति तु वंशे युवा इति सूत्रात् जीवति इति अनुवर्तते। ज्यायसि इत्युक्ते ज्येष्ठे इत्यर्थः। ज्यायां ज्यायांसो ज्यायांसः ज्यायसि इति। भ्रातरि जीवति सति इति पूर्वदेव। ज्येष्ठे भ्रातरि जीवति सति नाम ज्येष्ठभ्राता यदि जीवति तर्हि तत्र कनीयान् यः चतुर्थादिः ज्येष्ठे भ्रातरि जीवति सति पौत्रादेः यः कनीयान् चतुर्थादिः वर्तते। चतुर्थापत्यं कनीयान् चतुर्थापत्यं पौत्र पौत्रादेः यद् चतुर्थादिः यत् चतुर्थादि अपत्यमस्ति तस्यापि युवसंज्ञा भवति इति। ज्येष्ठे भ्रातरि जीवति सति ज्येष्ठभ्राता जीवति चेदपि पर्याप्तम्। पित्रादयः मृताः परन्तु ज्येष्ठभ्राता जीवति तदापि तत्र तद्वंशे पौत्रादिः यः कनीयान् वर्तते तस्यापि युवसंज्ञा भवति। नाम इदानीं गर्गस्य युवापत्यं कश्चित् अस्ति। पूर्वसूत्रेण जीवति तु वंशे युवा इति उक्तमासीत्। इदानीं तत्र गर्गादयः न जीवन्ति परन्तु तत्र चतुर्थाद्यपत्यमिदस्ति नाम युवापत्यमिदस्ति। तत्र नाम ज्येष्ठभ्राता जीवति कश्चित्। यतोहि स तु ज्येष्ठभ्राता तद्वंशीयः न भवति। अस्य गर्गस्य सः पौत्रः न भवति। यतोहि गर्गस्य भ्राता गर्गः गतः भ्राता जीवति इति चिन्तयन्तु। तर्हि यः तत्र कनीयान् वर्तते चतुर्थादिः पौत्रप्रभृतेः पौत्रादेः यदपत्यं चतुर्थादि वर्तते तस्यापि उपसंज्ञा भवति इति तात्पर्यम्। कनीयान् इत्युक्ते अनुजः। अतः चतुर्थादिः अनुजः युवसंज्ञश्च स्यादिति तस्य अस्य च वैलक्षण्यमस्ति।
अतः अनुजः इत्यर्थः पौत्रप्रभृति इत्यनुवृत्तं षष्ठ्या विवरणं यते बालमनोभाव अपत्यम् इत्यधिकृतं तस्यापत्यमिति सूत्रात् अपत्यमिति अस्ति अतः अत्र सर्वत्रापि पौत्रादेः यदपत्यम् इति नाम युवापत्यम् इति तात्पर्यम् तस्य नाम पौत्रादेः चतुर्थादेः अपत्यस्य युवसंज्ञा भवति अतः पौत्रादेः अपत्यमित्यर्थः फलितमाह चतुर्थादिरिति मृतेष्वपि पित्रादिषु तदेव उच्यते मृतेष्वपि पित्रादिषु पित्रादयः मृताः तथापि ज्येष्ठे भ्रातरि जीवति ज्येष्ठभ्राता जीवति तदा तु युवसंज्ञा भवति तथापि यः कनीयान् अनुजः यः अस्ति चतुर्थादिः तस्यापि यतो ज्येष्ठभ्राता जीवति चेत् अयं कनिष्ठः एव भवति तर्हि कनिष्ठः नाम अन्ये सर्वे गताः परन्तु चतुर्थापत्यस्य युवापत्यस्य अग्रजः जीवति ज्येष्ठभ्राता जीवति तद्वंशे अन्ये सर्वे गताः तथापि तस्य युवसंज्ञा भवति इति तात्पर्यम् अतः तत्र मूलपुरुषः नाम गर्गादिः भवेत् इति नास्ति युवसंज्ञा निमित्तम् एवं रूपेण मृतेषु पित्रादिषु ज्येष्ठे भ्रातरि जीवति सति युवसंज्ञा भवति इति युवसंज्ञार्थम् एतत् सूत्रम् अतः तत्र म, पूर्वं तावत् वंश्ये जीवति इति उक्तमासीत् वंश्ये पित्रादौ जीवति इति इदानीं तु ते न जीवन्ति परन्तु ज्येष्ठभ्राता जीवति तथापि तस्य चतुर्थापत्यस्य नाम अनुजस्य युवसंज्ञा भवति इति तात्पर्यम् अतः ज्येष्ठभ्रातुः युवसंज्ञा नास्ति कनी कनीयसः अनुजस्यैव युवसंज्ञा वर्तते इति तात्पर्यम् इदानीं तत्त्वबोधिन्याम् अवश्यार्थमयमारम्भः अवंश्यार्थः अयमारम्भः तर्हि एतत् सूत्रं किमर्थं पुनः युवसंज्ञाविधानार्थम् इति चेत् अवंश्यार्थः तत्र पूर्वं तावत् जीवति तु वंश्ये इति उक्तम् अत्र वंश्यं नावश्यकं ज्येष्ठभ्राता जीवति चेत् पर्याप्तं यतोहि भ्राता न वंश्यः भ्राता तत्र वंश्यः न भवति यद्यपि सः सोदरः अस्ति तथापि सः वंश्यः वंश्यपदेन न स्वीक्रियते वंश्यः कः भवति इत्युक्ते इदानीं मम अहमस्मि चेत् मम पिता पितामहः तस्य पिता एवं रूपेण एव भवति मम अग्रजः अस्ति चेत् तस्य पुनः पिता एवं रूपेण वक्तव्यम् अतः मम अग्रजः मम वंश्यः न भवति अतः तत्र भ्राता न वंश्यः इति लिखितम् यतोहि उत्पादकप्रबन्धः वंश्यः इदानीम् उत्पादकः इत्युक्ते तत्र पिता पितामहः एवमेव भवति ज्येष्ठभ्राता उत्पादको न भवति अतः तत्र वंश्यः न भवति इति कृत्वा एतद् अवंश्यार्थः अयम् आरम्भः इति उक्तम् अपत्यं पौत्रप्रभृति इत्यनुवृत्य पौत्रप्रभृतेः इति षष्ठ्या विपरणम्य व्याख्यानात् फलितमाह अतः अत्रापि ज्येष्ठे भ्रातरि जीवति सति पौत्रादेः यदपत्यं चतुर्थादिः कनीयान् युवसंज्ञो भवति इति सूत्रस्य अर्थः तदेव उच्यते अत्र अयमर्थः नाम अस्य सूत्रस्य एवमर्थः गर्गादिषु मृतेष्वपि गर्गादयः मृताः तथापि अग्रजे जीवति अग्रजः जीवति इति कारणेन अनुजे अनुजः युवसंज्ञको भवति इति तात्पर्यम् अनुजः युवसंज्ञको भवति इति तत्र अस्य आशयः अवगतम् अतः एतद् द्वितीयं सूत्रमस्ति तृतीयं सूत्रम् इदानीम् अग्रे अस्ति वान्यस्मिन् सपिण्डे स्थविरतरे जीवति इति सूत्रम् वा अन्यस्मिन् सपिण्डे स्थविरतरे जीवति अत्र विकल्पेन उच्यते एतावत्पर्यन्तं सूत्रद्वयेन नित्यं युवसंज्ञा उक्ता तत्र विकल्पेन
वान्यस्मिन् इहत्यं जीवति पदं तिङन्तम्। इहत्यम् इत्युक्ते अस्मिन् सूत्रे यत् जीवति इति पदमस्ति तत् तिङन्तम्। जीवति तु वंशे युवा इत्यत्र यत् जीवति इति पदमस्ति तत् सप्तम्यन्तम्। अतः न तु सप्तम्यन्तमिति वाचष्टे। जीवदेवेति जीवदेव युवसमुज्जं वा स्यात्। नाम अन्यस्मिन् इत्युक्ते भ्रातुः अन्यस्मिन् सपिण्डे स्थविरतरे जीवति सति पौत्रप्रभृतेः यदपत्यं चतुर्थादि तद् अपत्यं जीवति तद् युवसमुज्जं भवति इति। एवं रूपेण अत्र जीवति सति इति नास्ति। सपिण्डे स्थविरतरे जीवति सति इति पूर्वं तत्र जीवति इति अनुवृत्तं पदं कथयति। अन्यस्मिन् इत्युक्ते पूर्वं तावत् भ्रातरि ज्यायसे इति उक्तं। नाम ज्येष्ठभ्रातरं परित्यज्य अन्यस्मिन् सपिण्डे स्थविरतरे सपिण्डे सपिण्डे इत्युक्ते सपिण्डाः सप्तपुरुषाः भवन्ति। सपिण्डाः सप्तपुरुषाः भवन्ति। तादृशे सपिण्डे स्थविरतरे इत्युक्ते अत्यन्तं वृद्धः यः अस्ति सः यदि जीवति तदा पौत्रप्रभृते यदपत्यं तदपि जीवति। पौत्रप्रभृतेः पौत्रादेः अपत्यमपि जीवति। नाम अत्यन्तं वृद्धोऽपि जीवति पौत्रप्रभृति अपि जीवति। नाम पौत्रस्य अपत्यं नाम युवापत्यमपि जीवति तदा तस्य युवसमुज्जं विकल्पेन भवति। एवं रूपेण कंडीशन्स् एवं रूपेण तत्र नियमः। सपिण्डाः के इत्युक्ते तत्र उच्यते सपिण्डास्तु स्वयं पिता पितामहः प्रपितामहः पुनः प्रपितामहस्य पिता प्रपितामहस्य पितामहः प्रपितामहस्य प्रपितामहः। एवं रूपेण आहत्य षड् षड् पुनः स्वयम् इति कृत्वा आहत्य सप्त। पिता पितामह प्रपितामहः इति त्रयः। तस्यापि एवमेव पिता प्रपिता पिता पितामह प्रपितामह इति षट्। स्वयम् इति अयमस्ति खलु अन्तिमः। तर्हि आहत्य सप्तपुरुषाः सपिण्डाः भवन्ति। समानं पिण्डं नाम देहः यस्य सः सपिण्डः इति उच्यते। समानं पिण्डं नाम तावत्पर्यन्तं अत्र नैकट्यं भवति। तदनन्तरं पुनः दूरं भवति वंशः दूरं गतो भवति। अतः यथा आशौचनिर्णयावसरे 10 दिनानि आशौचं कश्चित् मृतश्चेत् यः सपिण्डो भवति तद् एकादशेयानि आशौचं गच्छति 10 दिनानि भवन्ति मृतश्चेत् जातश्चेत् वा। एवमेव तस्मात् पूर्वतनाः प्राक्तनाः यदि पितरः भवन्ति पूर्वजाः तत्र दिनत्रयम् इति पुनः इतोपि दूरे वर्तन्ते तर्हि एकं दिनम् एवं रूपेण तत्र आशौचनिर्णयः धर्मशास्त्रेषु उच्यते। अतः सपिण्डाः इत्युक्ते सप्तपुरुषाः नाम वंशजाः सप्तपुरुषाः इति। एवं मातृवंशेऽपि इत्यादि धर्मशास्त्रेषु प्रसिद्धम्। एवमेव तत्र मातृवंशेऽपि ज्ञातव्यं नाम स्वयं तत्र सा वर्तते तस्याः माता पुनः तस्याः मातृवंशेऽपि तत्रापि एवमेव नाम मातु इति नास्ति माता वर्तते तस्याः पिता तस्याः पितामहः प्रपितामहः एवमेव। अतः मातृवंशेऽपि नाम पितृवंशे मातृवंशः इत्युक्ते तत्र एवं रूपेण स्वीकरणीयम्। तदुभयथापि तत्र सपिण्डाः भवन्ति इति। एवं रूपेण मातृवंशेऽपि अतः मातुः अपि एवं रूपेण तत्र आशौचं भवति। स्थविरतरः कः इत्युक्ते अतिवृद्धः इति। जीवति इति सप्तम्यन्तम् अनुवृत्तं सपिण्डे सति इति सप्तम्यन्ते अन्वेति। जीवति सति सपिण्डे जीवति सति सः सपिण्डः अतिवृद्धः स्थविरतरः इति। नाम द्वावपि वृद्धौ स्तः तत्र यः वृद्धः सः स्थविरतरः इति तरप्रत्ययः तत्र द्वयोः उत्कर्षार्थः उच्यते।
अत्रत्यन्तु जीवति पदं तिङन्तम् अपत्ये अन्वेति सूत्रस्थं यद् जीवति पदमस्ति जीवति इति पदं तत् तिङन्तमस्ति तत् कुत्र अन्वेति इत्युक्ते अपत्ये अन्वेति तस्यापत्यमिति सूत्रात् यद् अपत्यमिति अनुवृत्तं तत्र अन्वेति अतः यदपत्यं जीवति नाम जीवति इति क्रियापदं यदपत्यं जीवति तद्युवसंज्ञं भवति इत्यर्थः एवञ्च भ्रातुः अन्यस्मिन् सपिण्डे स्थविरतरे जीवति सति पौत्रादेः यदपत्यं जीवति तद्युवसंज्ञं भवति इति सूत्रार्थः सम्पन्नः तदेव उच्यते ततश्च भ्रातुः अन्यस्मिन् वृद्धतमे वृद्धतरे इत्युक्ते अत्यन्तं यः वृद्धः अस्ति तादृशे वृद्धतमे सपिण्डे जीवति सति पौत्रप्रभृतेः यदपत्यं जीवदेव युवसंज्ञं वा स्यात् नाम यदपत्यं जीवति तद्युवसंज्ञं विकल्पेन भवति इति तात्पर्यम् एवञ्च तत्र एवं मूलमस्ति तत्र तत्त्वबोधिन्यामपि यः जीवति यः त्यं जीवति पदं तिङन्तं न तु सप्तम्यन्तमिति व्याचष्टे जीवदेव इति यः जीवति सः युवसंज्ञकः मृतस्तु स्थविरतरे जीवत्यपि गार्ग्यः एव न तु गार्ग्यायण नाम तत्र यः जीवति सः युवसंज्ञकः परन्तु मृतस्तु स्थविरतरे जीवत्यपि नाम यः युवसंज्ञः अस्ति यः युवसंज्ञां प्राप्नोति नाम चतुर्थादिः सः अमृतः परन्तु वृद्धः जीवति अत्यन्तं वृद्धः सः जीवति अयं मृतः तर्हि तदा तत्र युवसंज्ञा भवति वा इति नास्ति युवसंज्ञा नास्ति चेत् गार्ग्यायणः इति रूपं न भवति गर्गस्य गोत्रापत्यं गार्ग्यः इत्येव भवति एवं रूपेण तत्र सूक्ष्मतया अवगन्तव्यम् अत्र केचन विचाराः सन्ति अहं पुनः श्वः वदिष्यामि किञ्चित् अन्यत्र गन्तव्यमस्ति इदानीं यतः तत्र किञ्चित् महान् विचारः वर्तते अत इन् इति सूत्रपर्यन्तम् एवं रूपेण दीर्घविचाराः सन्ति अनन्तरं चिन्ता नास्ति ओके अस्तु श्वः ओके अस्तु महोदय धन्यवादः पठन्तः सन्ति वा अथवा कोऽपि प्रश्नः आसीत् पृच्छन्तु यद् भवान् अन्ते उक्तमस्ति तत् किञ्चित् न अवगतं पुनः पठित्वा श्वः पृच्छामि श्वः अवश्यम् श्वः पुनः वदिष्यामि एतत् सूत्रं पुनः उक्त्वा अग्रे गमिष्यामि यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां शारदां प्रणमाम्यहम् शारदा